श्रीगणेशाय नमः पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सभासवाः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः देवाऊचुः नमो मस्य कूर्मादिनास्वरूपैः सदा भक्तकार्योद्यतायार्तिहर्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदा रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै न स्मो नताः स्मः नमो दैत्यसन्तापिता मर्दुःखा बलध्वंसदम्भोलये विष्णवेते भुजङ्गेशतल्पेशयायार्कचन्द्रद्विनेत्राय तस्मै न स्मो नताः स्मः सङ्कटनासनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचिन्नसङ्कष्टैः पीड्यते कृपया हरेः सङ्कटनासनं विष्णुस्तोत्रम् श्रीगणेशाय नमः पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवाः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः देवा ऊचुः नमो मस्य कूर्मादिनास्वरूपैः सदा भक्तकार्योद्यतायार्तिहर्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदा शङ्खपदमारिहस्ताय रमावल्लभायासुराणां निहन्त्रे भुयङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तसमयि नताः स्मः नमो दैत्यसन्तापिता मर्द्यदुःखा बलध्वंसदम्भोलये विष्णवेते भुजङ्गेशतल्पेशयायार्कचन्द्रद्विनेत्राय तस्मै नताः स्मो नताः स्मः सङ्कटनासनं नाम स्तोत्रमेतत्पठेन्नरः स कदाच्चिन्नसङ्कष्टैः पीड्यते कृपया हरेः सङ्कटनासनं विष्णुस्तोत्रम् श्रीगणेशाय नमः पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवा सवाः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः देवा ऊचुः नमो मत्स्य कूर्मादिनास्वरूपैः सदा भक्तकार्योद्यतायार्तिहर्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदा रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै न ताः स्मो नताः स्मः नमो दैत्यसन्तापिता मर्दुःखा तल्पे विष्णवेते भुजङ्गेशतल्पेशयायार्कचन्द्रद्विनेत्राय तस्मै न ताः स्मो नताः स्मः सङ्कटनासनं नाम स्तोत्रमेतत्पठेऽनु नरः स संकष्टै पीड्यते कृपया हरेः सङ्कटनासनं विष्णुस्तोत्रम् श्रीगणेशाय नमः पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवाः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः देवा ऊचुः नमो मत्स्य कूर्मादिनास्वरूपैः सदा भक्तकार्योद्यतायार्तिहर्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदा शङ्खपदमालिहस्ताय ते स्तु रमावल्लभायासुराणां निहन्त्रे भुयङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तसमै नताः स्मः नमो दैत्यसन्तापिता मद्यदुःखा बलध्वंसदम्भोलये विष्णवेते भुजङ्गेशतल्पेशयायार्कचन्द्रद्विनेत्राय तस्मै नताः स्मो नताः स्मः सङ्कटनासनं नाम स्तोत्रमेतत्पठे नरः स कदाच्चिन्नसङ्कष्टैः पीड्यते कृपया हरेः सङ्कटनासनं विष्णुस्तोत्रम् श्रीगणेशाय नमः पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवाः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः देवा ऊचुः नमो मस्य कूर्मादिनास्वरूपैः सदा भक्तकार्योद्यतायार्तिहर्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदा रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नताः स्मो नताः स्मः नमो दैत्यसन्तापिता मर्द्यदुःखा तल्पे विष्णवेते भुजङ्गेशतल्पेशयायार्कचन्द्रद्विनेत्राय तस्मै नताः स्मो नताः स्मः सङ्कटनासनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचिन्नसङ्कष्टैः पीड्यते कृपया हरेः सङ्कटनासनं विष्णुस्तोत्रम्